अथ श्रीगणपतिः मङ्गलमालिकास्तोत्रं श्रीकण्ठप्रेमपुत्राय कौरी वामाङ्गवासिनी द्वात्रिंशत् 对。 स्ताय वन्द्याय पाशाङ्कुशधराय च श्रीमते गजकर्णाय श्रीगणेशाय मङ्गलं द्वयि मातुराय बालाय हेरम्बाय महात्मने विकटाय गुहा श्रीगणेशाय मङ्गलं कृष्णीशृङ्गायाजिताय श्री क्षिप्राभीष्टार्थदायिने सिद्धिबुद्धिप्रमोदाय श्रीगणेशाय मङ्गलं विलम्ब दूर्वादलसुपूज्याय श्रीगणेशाय मङ्गलं महाकायाय भीमाय महासेनाग्रजन्मने त्रिपुरारिवरोधात्रे श्री नागवद्धोदरायच च आमोदाय प्रमोदाय श्रीगणेशाय मङ्गलं विघ्नकर्त्रे धूम्रकाय विघ्नहर्ते शिवात्मने सुमुखायै कदन्ताय श्रीगणेशाय समस्त समस्तगणनाथाय विष्णुनेत्रोमकेतरे त्र्यक्षाय फालचन्द्राय श्रीगणेशाय श्री गणेशाय मङ्गलम् तुण्डिने कपिलाक्षाय श्रेष्ठाय ऋणहारिणे उद्धण्डोत्थण्डरूपाय श्रीगणेशाय मङ्गलम् कष्टहत्रे द्विदेहाय भक्तेष्ट जयदायिने विनायकाय विभवे श्रीगणेशाय मङ्गलं सच्चिदानन्दरूपाय निर्गुणाय गुणात्मने वटवे लोकगुरवे श्रीगणेशाय मङ्गलं श्रीचामुण्डा सुपुत्राय ैश्वर्यतायिनीं श्रीमहागणनाथस्य शुभां मङ्गलमालिकां यः पठेत् सततं वाणीं लक्ष्मीं सिद्धिमवाप्नुयात् इति श्रीकृष्णेन्द्ररचितं श्रीगणपतिमङ्गलमालिकास्तोत्रं सम्पू